जानकीकान्तस्मरणं जय जय राम राम। श्रीसीतालक्ष्मणभरतशत्रुघ्नहनुमत्समेत श्रीरामचन्द्रपरब्रह्मणे नमः। सर्गः 36 श्लोक नंबर 1। अथ षट्त्रिंशः सर्गः। भूय एव महातेजा हनूमान् पवनात्मजः अब्रवीत् प्रश्रितं वाक्यं सीताप्रत्ययकारणात्। वानरोऽहं महाभागे दूतो रामस्य धीमतः रामनामाङ्कितं चेदं पश्य देव्यङ्गुलीयकम्। प्रत्ययार्थं तवानीतं तेन दत्तं महात्मना समाश्वसिः भद्रं ते क्षीणदुःखफलाह्यसि। गृहीत्वा प्रेक्षमाणा सा भर्तुः करविभूषितं भर्तारमिव सम्प्राप्तं जानकीमुदिताभवत्। चारु तद्वदनं तस्यास्ताम्रशुक्लायते क्षणं बभूव हर्षोदग्रं च राहुमुक्त इवोडुराट्। ततः सा ह्रीमती बाला भर्तुः सन्देशहर्षिता परितुष्टा प्रियं कृत्वा प्रशशंस महाकपिम्। विक्रान्तस्त्वं समर्थस्त्वं प्राज्ञस्त्वं वानरोत्तम येनेदं राक्षसपदं त्वयैकेन प्रदर्शितम्। शतयोजनविस्तीर्णः सागरो मकरालयः विक्रमश्लाघनीयेन क्रमता गोष्पदीकृतः। न हि त्वां प्राकृतं मन्ये वानरं वानरर्षभ यस्य तेनास्ति सन्त्रासो रावणादपि सम्भ्रमः। अर्हसे च कपिश्रेष्ठ मया समभिभाषितुं यद्यसि प्रेषितस्तेन रामेण विदितात्मना। प्रेषयिष्यति दुर्धर्षो रामो न ह्यपरीक्षितं पराक्रममविज्ञाय मत्सकाशं विशेषतः। दिष्ट्या च कुशली रामो धर्मात्मा सत्यसङ्गरः लक्ष्मणश्च महातेजास् सुमित्रानन्दवर्धनः। कुशली यदि काकुत्स्थः किं न सागरमेखलां महीं दहति कोपेन युगान्ताग्निरिवोत्थितः। अथवा शक्तिमन्तौ तौ सुराणामपि निग्रहे ममैव तु न दुःखानामस्ति मन्ये विपर्ययः। कच्चिन्न व्यथते रामः कच्चिन्न परितप्यते उत्तराणि च कार्याणि कुरुते पुरुषोत्तमः। कच्चिन्न दीनः सम्भ्रान्तः कार्येषु न च मुह्यते कच्चित् पुरुषकार्याणि कुरुते नृपते सुतः। द्विविधं त्रिविधोपायमुपायमपि सेवते विजिगीषुः सुहृत् कच्चिन्मित्रेषु च परन्तपः। कच्चिन्मित्राणि लभते मित्रैश्चाप्यभिगम्यते कच्चित् कल्याणमित्रश्च मित्रैश्चापि पुरस्कृतः। कच्चिदाशास्ति देवानां प्रसादं पार्थिवात्मजः कच्चित् पुरुषकारं च दैवं च प्रतिपद्यते। कच्चिन्न विगतस्नेहो विवासान्मयि राघवः कच्चिन्मां व्यसनादस्मान् मोक्षयिष्यति राघवः। सुखानामुचितो नित्यमसुखानामनूचितः दुःखमुत्तरमासाद्य कच्चिद्रामो न सीदति। कौसल्यायास्तथा कच्चित् सुमित्रायास्तथैव च अभीक्ष्णं श्रूयते कच्चित्
कुशलं भरतस्य च मन्निमित्तेन मानार्हः कच्चिच्छोकेन राघवः कच्चिन्नान्यमना रामः कच्चिन्मां तारयिष्यति कच्चिदक्षौहिणीं भीमां भरतो भ्रातृवत्सलः भजिनीं मन्त्रिभिर्गुप्तां प्रेषयिष्यति मत्कृते वानराधिपतिः श्रीमान् सुग्रीवः कच्चिदेष्यति मत्कृते हरिभिर्वीरैर्वृतो दन्तनखायुधैः कच्चिच्च लक्ष्मणः शूरः सुमित्रानन्दवर्धनः अस्त्रविच्छरजालेन राक्षसान् विधमिष्यति रौद्रेण कच्चिदस्त्रेण रामेण निहतं रणे द्रक्ष्याम्यल्पेन कालेन रावणं ससुहृज्जनम् कच्चिन्न तद्धेम समानवर्णं तस्याननं पद्मसमानगन्धी मया विना शुष्यति शोकदीनं जलक्षये पद्ममिवातपेन धर्मापदेशात् त्यजतः स्वराज्यं मां चाप्यरण्यं नयतः पदातेः नासीद्यथा यस्य न भीर्न शोकः कच्चित् सधैर्यं हृदये करोति न चास्य माता न पिता न चान्यः स्नेहाद् विशिष्टोऽस्ति मया समो वा तावद्यहं दूतजिजीविषेयम् यावत् प्रवृत्तिं शृणुयां प्रियस्य इतीव देवी वचनं महार्थं तं वानरेन्द्रं मधुरार्थमुक्त्वा श्रोतुं पुनस्तस्य वचोभिरामं रामार्थयुक्तं विरराम रामा सीताया वचनं श्रुत्वा मारुतिर्भीमविक्रमः शिरस्यञ्जलिमाधाय वाक्यमुत्तरमब्रवीत् न त्वामि हस्तां जानीते रामः कमललोचनः तेन त्वां नानयत्याशु शचीमिव पुरन्दरः श्रुत्वैव च वचो मह्यं क्षिप्रमेष्यति राघवः चमुं प्रकर्षन् महतीं हरिवृक्षगणसंयुताम् विष्टम्भयित्वा बाणौघैरक्षोभ्यं वरुणालयं करिष्यति पुरीं लङ्कां काकुत्स्थः शान्तराक्षसाम् तत्र यद्यन्तरा मृत्युर्यदि देवा महासुराः स्थास्यन्ति पथि रामस्य सतानपि वधिष्यति तवादर्शनजेनार्ये शोकेन परिपूरितः न शर्म लभते रामसिंहार्दितैव द्विपः मन्दरेण च ते देवी शपे मूलफलेन च मलयेन च विन्ध्येन मेरुणा दर्दुरेण च यथा सुनयनं वल्गु बिम्बोष्ठं चारुकुण्डलं मुखं द्रक्ष्यसि रामस्य पूर्णचन्द्रमिवोदितम् क्षिप्रं द्रक्ष्यसि वैदेही रामं प्रस्रवणे गिरो शतक्रतुमिवासीनं नागपृष्ठस्य मूर्धनि न मांसं राघवो भुङ्क्ते न चैव मधुसेवते वन्यं सुविहितं नित्यं भक्तमश्नाति पञ्चमम् नैव दंशान्नमशकान् न कीटान्न सरीसृपान् राघवोपनयेत् गात्रात् त्वद्गतेनान्तरात्मना नित्यं ध्यानपरो रामो नित्यं शोकपरायणः नान्यच्चिन्तयते किञ्चित् स तु कामवशं गतः अनिद्रः सततं रामः सुप्तोऽपि च नरोत्तमः सीतेति मधुरां वाणीं
व्याहरन् प्रतिबुध्यते। दृष्ट्वा फलं वा पुष्पं वा यच्चान्यस्त्रीमनोहरम् बहुशोहा प्रियेत्येवं स्वशं स्वामभिभाषते। स देवि नित्यं परितप्यमानः त्वामेव सीतेत्यभिभाषमाणः धृतव्रतो राजसुतो महात्मा तवैव लाभाय कृतप्रयत्नः। सा रामसङ्कीर्तनवीतशोका रामस्य शोकेन समानशोका शरन्मुखेनाम्बुदशेषचन्द्रा निषेव वैदेहसुता बभूव। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 36 सर्गः। जानकीकान्तस्मरणम्। जय जय राम राम।